नमो नमः। शुभ संध्या। केंद्रीय संस्कृत विश्वविद्यालयः नवदेहली तस्य एतत् अनौपचारिक संस्कृत शिक्षण केन्द्रम्। एतस्य संस्कृत भाषा प्रमाणपत्र पाठ्यक्रम वर्गः। अत्र वयं गतवर्गे संस्कृत भाषा प्रमाणपत्र पाठ्यक्रमे द्वितीया विभक्तिं पठितवन्तः। द्वितीया विभक्त्याः अभ्यासं कृतवन्तः। द्वितीया विभक्ति सर्वनाम शब्दानाम् अपि अभ्यासं कृतवन्तः। किञ्चित् पुनरावर्तन निमित्ते वयं वाक्य व्यवहार पुस्तकस्य अभ्यासान् पश्यामः। अभ्यासं पश्यामि, अहम् अभ्यासं पश्यामि, अहम् अभ्यासौ पश्यामि, अहम् अभ्यासान् पश्यामि, वयम् अभ्यासं पश्यामः, वयम् अभ्यासं पश्यामः, वयम् अभ्यासौ पश्यामः, वयं पश्यामः अभ्यासौ, वयम् अभ्यासान् पश्यामः। स्पष्टम्? संख्या व्यवहारः पुस्तकम्। वाक्यव्यवहारः पुस्तकम्। पृष्ठसंख्या 80+100। पृष्ठसंख्या 80+100। अभ्यासः 100। अभ्यासः 180। पुस्तकम् अस्ति उद्घाटयन्तु। अहं फलकं दर्शयामि, स्क्रीन दर्शयामि। अभ्यासः 100। अभ्यासः 100। पाठ्यबिन्दुः अकारान्त नपुंसकलिङ्ग शब्दानाम् बहुवचन द्वितीया बहुवचन प्रयोगाः। द्वितीया विभक्ति एकवचनं, द्विवचनं, बहुवचनम्। अत्र द्वितीया विभक्ति बहुवचन प्रयोगाः। एतस्य अभ्यासस्य पाठ्यबिन्दुः अस्ति द्वितीया बहुवचन प्रयोगाः। समीचीनम्। सूचना उदाहरणानुगुणं वाक्यानि पूरयन्तु। उदाहरणानुगुणं वाक्यानि पूरयन्तु। उदाहरणमस्ति अहं नयामि। उदाहरणम् अहं पुष्प नयामि, अहं पुष्पाणि नयामि, अहं पुष्पाणि नयामि। पत्र अहं रिक्तस्थानं नयामि। रिक्तस्थानपूर्ति पत्रं पत्राणि पुष्प पुष्पाणि, पत्र पत्राणि। पूर्णं वाक्यम् अहं पत्राणि नयामि। सुन्दरम्। अहं पत्राणि नयामि। बहु उत्तमम्, अभिनन्दनम्। अहं वस्त्र नयामि। अहं वस्त्राणि नयामि। वस्त्र वस्त्राणि, पुष्प पुष्पाणि, पत्र पत्राणि। हाँ, जागृति महोदय, अग्रिमं वाक्यं चतुर्थं वाक्यं वदतु। अहं यन्त्राणि नयामि। अहं यन्त्राणि नयामि। समीचीनं। मंजुला महोदय, चक्र। आम् आचार्य। चक्र। अहं चक्राणि नयामि। समीचीनं, बहु उत्तमं। प्रवीणा महोदय, सप्तमं वाक्यं। हाँ,
षष्ठं वाक्यं वदतु मीना रावल महोदय। अहम् अहं चित्राणि नयामि। सुंदरम। हाँ, अंतिमं वाक्यं सप्तमं प्रवीणा महोदय। हाँ वदतु। रूपकं नयामि अहं ब- रूपके नयामि अहं रूप्यकाणि नयामि। सुंदरम, बहु उत्तमम्। अहं रूप्यकं नयामि, अहं रूप्यके नयामि, अहं रूप्यकाणि नयामि। अत्र उत्तरं किमस्ति? अहं रूप्यकाणि नयामि। रूप्यकाणि नयामि। नयामि। सुंदरम। हाँ, तर्हि एकवचनमपि आवश्यकं, द्विवचनमपि आवश्यकं, बहुवचनमपि आवश्यकं। ज्ञानरूपेण व्यवहाररूपे अत्र बहुवचनस्य प्रयोगः। प्रथम द्वितीय तृतीय वाक्ये मिनल मुंदड़ा मिनल महोदय। चतुर्थं वाक्यम् एकवचनं द्विवचनं बहुवचनं त्रीणि अपि वचनानि। मिनल महोदय। यंत्र अहं नयामि। अहं यन्त्रं नयामि। अहं यन्त्रे नयामि। अहं यन्त्राणि नयामि। सुंदरम, बहु उत्तमम्। पंचमं वाक्यम् एकवचनं द्विवचनं नयामि अहं चक्रे नयामि अहं चक्राणि नयामि। सुंदरम। एकवचनं अहं न श्रुतवान्। चक्र नयामि अहं चक्रं नयामि अहं चक्रं नयामि। अस्तु, सुंदरम, बहु उत्तमम्। राधा महोदय। राधा महोदय। षष्ठं नयामि चित्राणि नयामि। सुंदरम, बहु उत्तमम्। रश्मि पटेल, रश्मि महोदय। तृतीयं वाक्यम्। आम् आचार्य। तृतीयं तृतीयं वाक्यम् कौन सा एकवचनं वाक्य? द्विवचनं बहुवचनं। तृतीयं तृतीयं तीसरा रूप्यकं। थर्ड। हाँ। अहं तीसरा वस्त्रं वस्त्र। नयामि। हाँ, अहं वस्त्रं नयामि। अहं वस्त्रे नयामि। अहं वस्त्राणि नयामि। सुंदरम, बहु उत्तमम्। अभिनन्दनम्। अत्र नपुंसकलिङ्ग शब्दाः सन्ति। अग्रे अन्यत् वाक्यमस्ति अहं नयामि, सः नयति, सा नयति, त्वं नयसि। नयसि। त्वं नयसि। हाँ, वैष्णवी महोदया। आम् आचार्य। द्वितीयं वाक्यम् एकवचनं द्विवचनं बहुवचनं वदतु, किन्तु त्वं नयसि इति प्रयोगं कृत्वा वदतु। आम् आचार्य। त्वं त्वं पत्र। अहं पत्रम् आएगा ना। त्वं आम्, सत्यम्। त्वं पत्रं नयसि। त्वं पत्रे नयसि। त्वं सुन्दरं, पत्राणि नयसि। बहु उत्तमं। राधा महोदय। आम् आचार्य। षष्ठं वाक्यं त्वं प्रयोगं कृत्वा वदतु। त्वं चित्रं नयासि त्वं चित्रे नयासि नयसि। त्वं चित्राणि नयासि। सुन्दरं। त्वं चित्रं नयसि, त्वं चित्रे नयसि, त्वं चित्राणि नयसि। बहु उत्तमं। युवां नयथः, यूयं नयथ, यूयं प्रयोगं कृत्वा लता महोदया किं वदति वा? लता देसाई।
यूयम यूयं यन्त्रं नयसि यूयम त्वं नयसि लता महोदय त्वं नयसि युवां नयथः यूयं नयथ। मेरी आवाज आ रही है महोदय? हाँ अधुना आगच्छति। त्वं बोल रहे हैं लता जी। यूयं। नहीं आवाज नहीं है। सर सबको म्यूट होने को बोलिए ना, सिर्फ उनको अनम्यूट होने को बोलिए प्लीज। वॉइस ब्रेक हो रही है इसकी वजह से। श्रीमान अम्बरीश महोदय अनम्यूट करोतु कृपया वाक्यं वदतु। आम स्वागतम। सर त्वम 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 वाला बोलना है। यूयम वाला बहुवचन वदति वा? यूयम, हाँ। यूयम पत्रम नयथ। सुंदरम। यूयम वस्त्रम नयथ। द्विवचनम वस्त्रम द्विवचनम। अच्छा, यूयम यूयम वस्त्रम नयथ। यूयम वस्त्रे नयथ। यूयम वस्त्राणि नयथ। सुंदरम। त्वं वस्त्रं नयसि युवां वस्त्रं नयथः यूयं वस्त्रं नयथ। त्वं युवां यूयं बहुवचन किंतु यूयं वस्त्रं शब्दस्य एकवचनं द्विवचनं बहुवचनं। यूयं वस्त्रं नयथ यूयं वस्त्रे नयथ युवां क्षम्यतां यूयं वस्त्रं नयथ यूयं वस्त्रे नयथ यूयं वस्त्राणि नयथ। सुंदर बहु उत्तमम्। अग्रे अस्ति अस्तु लता महोदय भवती शृणोतु, चिंता नास्ति। अर्पिता महोदय शृणोति, अनन्या रेखे समीचीनम्। चिंता नास्ति। त्वं पुष्पं अग्रे अस्ति। हाँ वदतु, का वदति? नयति। विनोद महोदय। हाँ। त्वं पुष्पं नयति। त्वं नयसि त्वं नयसि युवां त्वं नयसि पुष्पं नयथ। यूयं पुष्पं नयथ। सुंदरम सुंदरम। अग्रे नयति क्रीणाति। स पुष्पं नयति। सा पुष्पं नयति। सा पुष्पे नयति। सा पुष्पाणि नयति। सुंदरम। सः अग्रे चित्रं अन्य नयति। वाक्यं पर्याप्त। स ओके स चित्रं नयति। स चित्रे नयति। स चित्राणि नयति। पर्याप्तं सुंदरम। हाँ नेहाल महोदय भवान वदति वा? आम आचार्य। वदतु। अहम् आवां वयम् आवां नयामः। षष्ठं वाक्यं चित्र आवां नयावः। आम आचार्य। अहम चित्रं नयामि। अहम आवां चित्रं नयावः। अहम चित्रं सॉरी आवाम अहम आवाम वयम
वयम वयम चित्रम नयामः। वयम चित्रम नयामः। सुंदर। आवाम चित्रम नयावः। एतत् वाक्यं भवान् उक्तवान्। एतस्य एकवचनं द्विवचनं बहुवचनं। चित्र शब्दस्य एकवचनं द्विवचनं बहुवचनं। आम् आचार्य। प्रश्नम् अवगच्छति? अहम् आम् आचार्य। आवाम् अहं आवाम् चित्रम् आवाम् आचार्य। आवाम चित्रम नयावः। आवाम चित्रे नयावः। आवाम चित्राणि नयामः। नया अहं वदामि वा? नयावः। नयावः। हाँ, वदतु हर्ष। स्वागतम्। हर्ष वदतु। अहं वदामि वा? आम् आम् वदतु हर्ष। मम ध्वनिः आगच्छति? शृणोति भवान्? आम् आचार्य। कौन सा मैं बोलूं? वद। मतलब सर। पंचमं वाक्यं। पंचमं वयं नयामः। एकवचनं द्विवचनं बहुवचनं। ओके। स्वागतम्। वयं चक्रं नयामः। वयं सुन्दरम्। चक्रे नयामः। वयं सुन्दरम्। चक्राणि नयामः। बहु उत्तमम्। अभिनन्दनम्। पश्यन्तु, अत्र वाक्यानि सन्ति। केवलम् एकवचने दत्तमस्ति अथवा बहुवचने अथवा द्विवचने, प्रथमपुरुषे अथवा मध्यमपुरुषे अथवा उत्तमपुरुषे। एकम् उदाहरणरूपेण अस्ति, किन्तु वयं किं कुर्मः? एकम् एव वाक्यं प्रथमपुरुषे अस्ति तर्हि मध्यमपुरुषे उत्तमपुरुषे परिवर्तयामः। एकवचने अस्ति तर्हि एकवचनात् द्विवचने बहुवचने अपि परिवर्तयामः। एतेन भाषाभ्यासः सम्यक् भवति। एषः अभ्यासः सर्वेषां कृते स्पष्टः वा? आम् आचार्य। महोदय। स्पष्टम् अथवा कष्टम्? स्पष्टं। स्पष्टम् अस्ति, कष्टं नास्ति। कस्य कष्टमस्ति? हस्तम् उपरि करोतु। कष्टमस्ति। सुंदर। आचार्य जी। गुरु महोदय, एक दिन क्लास छूट जाता है तो कस्टम हो जाता है हमारा। हाँ, तो अब वो क्या करे? उसका तो अब स्वयं जिम्मेवारी लेनी पड़ेगी। लेकिन आचार्य जी। आपस में सहयोग है हमारे पास, एक दूसरे का हम सहयोग लेकर कर सकते। किसी दिन बहुत अनिवार्यता है, नहीं आ पाई, तो वर्ग में ही किसी ऐसे साथी को ढूंढ लीजिए, उनसे थोड़ा सा हम अपडेट ले सकें। एक दूसरे का सहयोग लेना भी चाहिए और सहयोग करना भी चाहिए। थोड़ा थोड़ा सहयोग लेके करेंगे तो हो जाएगा, चिंता मत। हाँ, अस्तु, अग्रे चलामः। द्वितीयम् उदाहरणम्। आचार्य जी। हाँ, वदतु। जी हाँ, जागृति। ऐसा नहीं होता है क्या? अहम चित्रम नयामि, आवाम चित्रे नयावः, वयम चित्राम नयामः, ऐसा फॉर्मेशन नहीं होता है सेंटेंस का? हो सकता है, कर सकते हैं, अनिवार्यम नास्ति। मैं एक चित्र भी ले सकता हूँ, अहम चित्रम नयामि। मैं दो चित्र भी ले जा सकता हूँ, ले सकता हूँ ना मैं दो चित्र? हाँ। हाँ, तो क्या बोलेंगे? जैसे अहम आवाम चित्रे वयम। नयामि। समझ गया आपका प्रश्न, मैं ओके। समझ गया, उसी का समाधान दे रहा हूँ मैं। हाँ। मैं एक चित्र ले जा सकता हूँ ना? यदि मैं एक ही चित्र लेता हूँ तो अहम चित्रम नयामि। मैं दो चित्र ले रहा हूँ, अहम चित्रे नयामि। और मैं बहुत सारे चित्र ले रहा हूँ, 3, 4, 5, तभी अहम चित्राणि नयामि। ऐसा हो सकता है कि नहीं? हो सकता है। हो सकता है। आवाम, हम दो व्यक्ति हैं, मैं और आप। अहम भवति आवाम। आवाम एकम चित्रम नयावः। हम दोनों मिलके एक ही चित्र ले सकते। संभवम अस्ति न वा? आम् आचार्य। तो यदि एकम चित्रम अस्ति तर्हि चित्र शब्दस्य एकवचनम्। आवाम, हम दो है लेकिन चित्रम एकम। आवाम चित्रम नयावः। हम दोनों अलग अलग एक एक चित्र ले रहे हैं, अथवा मिलकर के दोनों दो चित्र ले रहे हैं। जैसे एक चित्र मिल के लिया था, वैसे दो चित्र अलग अलग ले अथवा मिल के।
आवाम चित्रे, चित्राणि बहूनि न द्वे, आवाम चित्रे नयावः। और हम सब बहुत सारे, हम दोनों बहुत सारे चित्र ले रहे हैं, आपने भी 5 लिए, मैंने भी 3-4 लिए, अथवा मिलकर के 5 लिए तो भी आवाम चित्राणि, चित्राणि अधिकानि, तर्हि चित्र शब्द से बहुवचन, किंतु आवाम द्वौ एव द्विवचन, आवाम चित्राणि नयावः। वयम, हम सब मिलकर के एक ही चित्र ले रहे हैं, संभवम अस्ति न वा? ग्रुप मध्ये एकमेव चित्रं स्वीकुर्मः, वयम चित्रं नयामः, चित्रम एकम, अतः चित्र शब्दस्य एकवचन। हम सब मिलकर के चित्रद्वयं स्वीकर्तुं शक्नुमः वयम्? आम् आचार्य। वयं चित्रे नयामः, वयं नयामः बहुवचन, किंतु चित्रद्वयम्, अतः चित्रे, वयं चित्रे नयामः, वयं बहूनि चित्राणि, वयं चित्राणि नयामः। अब ऐसा भी कर सकते हैं, प्रत्येक व्यक्ति एक एक चित्र ले रहा है, अहम चित्रम नयामि, अहम नयामि भवती नयति, आवाम चित्रे नयावः, वयं सर्वे एकम एकम चित्रं स्वीकुर्मः, किन्तु वयं बहु, अतः चित्राणि अपि बहूनि, वयं चित्राणि नयामः। ऐसा भी बोल सकते हैं और वैसा भी। कैसे बोलना है? आवश्यकतानुसारं वदामः। स्पष्टं सर्वेषाम्? आम् आचार्य। प्रथम पुरुषे अहम नयामि स्थाने त्वं नयसि, युवां नयथः, यूयं नयः, सः बालकः, सः पुरुषः, सः युवकः, सः नयति, सः चित्रं नयति, सः चित्रे नयति, सः चित्राणि नयति, सः सः तौ तौ चित्रं नयतः, तौ चित्रे नयतः, तौ चित्राणि नयतः, सः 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 ते ते नयन्ति, ते नयन्ति, ते चित्रं नयन्ति, ते चित्रं नयन्ति, ते चित्रे नयतः, ते चित्रे नयन्ति, ते सः तौ ते बहुवचनं, ते चित्रे नयन्ति, ते चित्राणि नयन्ति, एवमेव स्त्रीलिंगे सा चित्रं नयति, ते चित्रं नयतः, ताः चित्रं नयन्ति, सा चित्रे नयति, ते चित्रे नयतः, ताः चित्रे नयन्ति, सा चित्राणि नयति, ते चित्राणि, सा चित्राणि नयति, ते चित्राणि नयतः, ताः चित्राणि नयन्ति। चिंतनम अधिकम मास्तु, चिंतनम अधिकम मास्तु, किंचित चिंतनम करोतु प्रयोगम करोतु, वाक्य निर्माणम, चिंतनम अधिकम करोति वाक्य निर्माणम अल्पम करोति तर्हि अत्र कृशरम खिचड़ी निर्माणम भवति, अतः चिंतनम करोति तावत् प्रैक्टिकल करोतु, अप्लाई करोतु, प्रायोगिकम प्रत्यक्षिकम, तेन दोषः अपि अस्ति ज्ञानं भवति, गुणः अस्ति ज्ञानं भवति। अस्तु, अग्रिमः अभ्यासः अस्ति, साक्षात् चलामः। क्रीणाति, सः नयति, सा नयति, एवमेव क्रीणाति, क्रीणाति इत्युक्ते क्रयं करोति, खरीदना, बाई। सा महिला, सा महिला क्रीणाति, सा फलक, फलक जानन्ति सर्वे? बोर्ड, बोर्ड, बैनर, फलक। सा फलक क्रीणाति, एक वचनम द्विवचनम बहुवचनम, फलक शब्दस्य एक वचनम द्विवचनम बहुवचनम। वाक्यानि वदतु अनन्या महोदया। सा फलकं
क्रीणाति सा फलके फलके सम्यक् क्रीणाति सा फलकानि क्रीणाति सुन्दरं सा अस्ति तस्य स्थाने त्वं शब्दस्य प्रयोगं करोति त्वं क्रीणासि त्वं फलकं क्रीणासि त्वं फलके क्रीणासि त्वं फलकानि क्रीणासि त्वं मास्तु अहं वद अहं फलकानि क्रीणामि एकवचनम् अहं फलकं क्रीणामि अहं फलकं क्रीणामि अहं फलके क्रीणामि अहं फलकानि क्रीणामि सुन्दरं बहु उत्तमं सर्वेषां स्पष्टं सा क्रीणाति सः क्रीणाति त्वं क्रीणासि अहं क्रीणामि स्पष्टम् आम् आचार्य अस्तु समीचीनम् अग्रिमं वाक्यं संजय महोदय भवान् प्रयत्नं करोति वा आम् आचार्य कृपया सा युतकं क्रीणाति सा युतके क्रीणाति सा युतकानि क्रीणाति त्वं युतकं क्रीणासि त्वं युतके क्रीणासि त्वं युतकानि क्रीणासि सुन्दरम् अहं युतकं क्रीणामि अहं युतके क्रीणामि अहं युतकानि क्रीणामि सुन्दरं बहु उत्तमम् अभिनन्दनं धन्यवादः आचार्य आचार्य जी युतक इत्युक्ते किम् शर्ट नूतनः शब्दः युतकं षट् अस्तु तृतीयं वाक्यं अहं नाम वदामि पूर्वा महोदय पूर्वा सरदेसाई प्रयत्नं करोति वा आम् आचार्य सा कराशुकं क्रीणाति सा क्रीणाति सा कराशुके क्रीणाति सा कराशुकानि क्रीणाति सुन्दरं त्वं कराशुकं क्रीडासि सुन्दरं त्वं कराशुके क्रीडासि त्वं कराशुकानि क्रीडासि सुन्दरं बहु उत्तमम् अग्रिमं वाक्यं निर्मला महोदय करांशुक इत्युक्ते आम् आचार्य कुर्ता करांशुकम् इत्युक्ते कुर्ता कौन सा वाक्य आचार्य अग्रिमं वाक्यं किम् अस्ति संख्या पुस्तक चतुर्थ सा पुस्तकं क्रीणाति सा पुस्तके क्रीणाति सा पुस्तकानि क्रीणाति सा स्थाने भवान् करोतु भवान् क्रीणाति भवान् पुस्तकं क्रीणाति भवान् पुस्तके क्रीणाति भवान् पुस्तकानि क्रीणाति सुन्दरं बहु उत्तमं भवान् शब्दस्य बहुवचनं किम् अस्ति भवान् द्विवचनं भवतः आचार्य भवन्तः प्रथमा विभक्ति बहुवचनं भवान् भवन्तौ भवन्तः द्वितीया भवतः अहं प्रथमां पृच्छामि भवान् एकवचनमस्ति तस्य भवन्तः सम्यक् भवान् क्रीणाति भवन्तः क्रीणन्ति णा नास्ति क्रीणन्ति भवन्तः पुस्तकं क्रीणन्ति एकवचनं द्विवचनं बहुवचनं वदतु
ओके भवान् भवन्तः पुस्तकं भवन्तः बहुवचन। भवन्तः पुस्तक का भी करूँ आचार्य? हाँ, पुस्तक का ही एक वचनम द्विवचनम बहुवचन करना है। भवन्तः ऐसा ही रहेगा तीनों वाक्यों में। हाँ, भवन्तः पुस्तकं क्रीणन्ति भवन्तः पुस्तके क्रीणन्ति भवन्तः पुस्तकानि क्रीणन्ति। सुंदर, बहु उत्तम, अभिनंदन। देखिए, परिवर्तनम एक समानम एव प्रतिवारम मास्तु, किन्तु व्यवस्थित रूपेण गच्छामः। सः त्वम् अहं, सा त्वम् अहं, सः सा भवान् भवती, भवान् भवन्तौ भवन्तः, भवती भवत्यौ भवत्यः, एकम एकम व्यवस्थित रूपेण वयं कृत्वा गच्छामः। अवगच्छन्ति? समझ? आम् आचार्य। आचार्य भवान् भवन्तौ क्रीणाति एतस्य द्विवचनं वयम् अग्रिमे पठामः, अतः साक्षात् बहुवचनं स्वीकृतवान्। किञ्चित् भूमिकारूपेण अहम् अत्र स्वीकरोमि। हाँ, प्रवीण महोदय वदतु। सर, पुष्प पुष्पाणि, तो काष्ठ काष्ठानि क्यों नहीं? हाँ, काष्ठानी, काष्ठ में जो है कुछ अक्षर ऐसे हैं जहां पर न होता है, कुछ अक्षर ऐसे हैं जहां न होता है। पुष्प में श के बाद में जो अक्षर है वो पारदर्शी है, इसलिए न होता है। काष्ठ में जो ठ अक्षर है वो उसमें नहीं आता है। तस्य कृते नियमः अस्ति अनंतरम वदामि, तब तक के लिए गुरु वाक्यम प्रमाणम। क्यों नहीं हुआ? गुरु जी ने बोला इसलिए नहीं हुआ। गुरु जी बहुत सर्वशक्तिमान है। जब तक आप नहीं सीखते तब तक के लिए, जब आप सीखे तो आप सर्वशक्तिमान। अत्र नियम अनंतरम नियमं पठामः। अधुना नियमस्य तत्कालम् आवश्यकता नास्ति। अतः पुष्पम पुष्पाणि, काष्ठम काष्ठानि, होता है तो न होने की संभावना रहती है, अनिवार्यता नास्ति। उसके लिए नियम और व्यवस्था अस्ति, किंतु व्यवस्था कृते अनंतरम अहम नियमं बोधयामि, अधुना तत्कालं मास्तु। तावत् पर्यन्तं पुष्पम पुष्पाणि काष्ठम काष्ठानि। क्यों नहीं है इस विषय को अधुना त्यजामः। चलति? कष्टम तो नास्ति? छोड़ सकते ना आचार्य? मेरे लिए इतना तो छोड़ेंगे ना? ठीक है, सीखेंगे जरूर, तब तक के लिए। अग्रे अस्ति पंचमं वाक्यं साधन। साधन, साधनस्य कृते वाक्यं वदतु। एकक्षणं नाम वदामि। जाई पंडित, जाई महोदय। आम्, सा साधनं क्रीणाति, सा साधने क्रीणाति, सा साधनानि क्रीणाति। सुंदर। सा ते, ते द्विवचन, ताः बहुवचन, ताः क्रीणन्ति। ता साधनं क्रीणाति, क्रीणन्ति, ताः क्रीणन्ति, ताः साधनानि क्रीणन्ति। हाँ, एक वचन, साधन शब्दस्य एक वचन, ताः साः साधनं क्रीणाति। धैर्यपूर्वक, जाई महोदय आराम से। ताः क्रीणन्ति, अब बीच में साधन शब्द से एक वचनम, साधन शब्द से द्विवचनम और साधन शब्द से बहुवचनम। ताः क्रीणन्ति प्रारंभे अंते ऐसा ही रहेगा। आहा, ताः साधनं क्रीणाति, ताः क्रीणन्ति, सॉरी, ताः साधनं क्रीणन्ति, सुंदरम, ताः साधने क्रीणन्ति, सुंदरम, ताः साधनानि क्रीणन्ति। सुंदरम, बहु उत्तम। ताः बहुवचनम् अस्ति तर्हि क्रीणन्ति बहुवचनं, तत्र परिवर्तनं नास्ति। ताः साधनं क्रीणन्ति, ताः साधने क्रीणन्ति, ताः साधनानि क्रीणन्ति। ताः क्रीणन्ति इति समानं,
साधनं साधने साधनानि परिवर्तनं भवति। उत्तमः प्रयत्न, अभिनंदन। ये समझ में आ रहा है ना आपको क्या मैं करवा रहा हूँ? आचार्य जी, क्रीणांति क्रीणांति नहीं होता है, क्रीणंति होता है। क्रीणंति होता है, क्यों होता है उसको अगले ही पाठ में हम पढ़ने जा रहे हैं, तत्र स्पष्टम कर। फिर प्रथम पुरुष द्विवचन क्रीणतः होता है। न न अतएव वदामि एतत् सर्वमपि वयम् अग्रिमपाठे पठामः। अगला पाठ इसी का है, अतः तत्र एव अहं व्याख्यानं करोमि। द्विवचनं किं भवति, सीधा बहुवचन इसलिए लेके चला आपको, उस पाठ की भूमिका बन जाए और आपके मन में एक जिज्ञासा जो आई है वो पैदा हो। किंतु समाधानम् अग्रिम पाठे करोमि। अत्र पाठ्यबिन्दुः भिन्नः अस्ति, तत्र पाठ्यबिन्दुः भिन्नः अस्ति। चलति खलु? धैर्यमस्ति तावत्? सुन्दरं। धर्मस्य प्रथमं लक्षणमस्ति धैर्यम्। अतः किञ्चित् किञ्चित् वयमपि धैर्यस्य कृते अभ्यासं कुर्मः। सम्यक्। द्वितीका महोदय, भवती प्रयत्नं करोति वा? सप्तमं वाक्यं। सा वातायनं क्रीणाति। सा वातायने क्रीणाति। सुन्दरं। सा वातायनानि क्रीणाति। सा ते ताः पुल्लिंग में, स्त्रीलिंगे, ताः बहुवचने स्त्रीलिंगे। सः तौ ते, ते बहुवचने अस्ति पुल्लिंगे। ते मनुष्याः वातायन क्रीणन्ति, ते क्रीणन्ति। पुल्लिंग का वाक्य बनाना है बहुवचनस्य। ते वातायन क्रीणाति। क्रीणन्ति। क्रीणन्ति। तो स्त्रीलिंग में ते होता है तो द्विवचन होता नहीं, है। स्त्रीलिंग पे नहीं जाना, इसीलिए मैंने आपको डाइवर्ट किया है पुल्लिंग पे। अच्छा। ते वातायनम क्रीणन्ति एक वचनम, वातायन शब्द से द्विवचनम। ते वातायने क्रीणन्ति। सुंदर, ते बहुवचन। वातायनानि क्रीणन्ति। सम्यक्। त्वं वातायनं क्रीडसि। क्रीणासि। क्रीणासि। युवां वातायनं युवां नहीं, त्वं वातायनं क्रीणासि। वातायन शब्द से द्विवचन। अच्छा, त्वं वातायने क्रीणाति। सुंदर, क्रीणासि। त्वं वातायनानि क्रीणासि। क्रीणासि, सुंदर, बहु उत्तमम्। एतानि अग्रिमवाक्यानि स्वयं कर्तुं शक्नुवन्ति खलु? यानं, व्यजनं, मोदकं, फलं। सः क्रीणाति, सा क्रीणाति, भवान् क्रीणाति, भवती क्रीणाति, त्वं क्रीणासि, अहं क्रीणामि, सः तौ ते क्रीणन्ति, सा ते ताः क्रीणन्ति, भवान् भवन्तौ भवन्तः क्रीणन्ति, भवती भवत्यौ भवत्यः क्रीणन्ति। एवं प्रकारेण एषः अभ्यासः। अत्र उत्तरं केवलं बहुवचनस्य लिखामः, किन्तु अस्माकं मनसि अभ्यासः भवतु, अभ्यासः आवश्यकः। एतदर्थम् अहं किञ्चित् विस्तृतम् अभ्यासं स्वीकृतवान्। ये जो एक्सरसाइज की है, आपने अभ्यास किया है, वो एक्स्ट्रा किया है, किन्तु एतेन भवतां मस्तिष्कस्य चिन्तनं सम्यक् भवति। केवलं वयं पुस्तके पाठः अस्ति, अभ्यासः अस्ति, अतः पठामः, पठित्वा पाठ्यपूर्तिम् अथवा औपचारिकतापूर्तिं न कुर्मः। भाषायाः अवगमनं, बोधः अपि भवति। भवन्तः सर्वे दिवसे अर्धघण्टा संस्कृतेन चिन्तनं कुर्वन्तु, वयं चिन्तनं कुर्मः इति सङ्कल्पं कृतवन्तः। स्मरन्ति वा? आम् आचार्य। कुर्वन्ति वा? प्रारम्भं कृतवन्तः वा? ये केवलम् अर्धघण्टा, प्रातः, मध्याह्ने, सायं अथवा रात्रि, इच्छानुसारं। किन्तु एषः अर्धघण्टा, अहं केवलम् अत्र अर्धघण्टा मध्ये केवलं संस्कृतेन चिन्तनं करोमि, संस्कृतेन वदामि, वार्तालापं करोमि, पश्यामि अपि संस्कृतेन, वदामि अपि, शृणोमि अपि, युद्धमपि आवश्यकं तर्हि संस्कृतेन करोमि, रोदनम् आवश्यकं, हास्यं सर्वमपि संस्कृतेन करोमि।
इति सङ्कल्पं कुर्वन्तु, तस्य सङ्कल्पस्य पालनमपि कुर्वन्तु। सम्भवम् अस्ति अथवा न? यदि संस्कृतेन करोमि? हाँ अवश्यं, रोदनमपि संस्कृतेन। पाकशालायां यदि क्रोधः आगच्छति, वेल्लनीं दर्शयतु, अत्र वेल्लनी अस्ति, ताडयामि संस्कृतेन, अन्यथा मास्तु। ताडयति तर्हि संस्कृतेन, अन्यथा मास्तु। नामद्वयं भवति, अथवा तु भाषायाः प्रयोगः भवति अथवा युद्धस्य विरामः भवति। एषः नियमः यदि यूक्रेन् मध्ये भवति, रशिया मध्ये, तत्र युद्धस्य शान्तिः भवति, तत्र नास्ति। अतः अत्र वयं कर्तुं शक्नुमः। सम्भवति? आम्, तद् प्रयत्नं कुर्वन्तु, असम्भवं किमपि नास्ति। महाभारतस्य युद्धं भवति स्म, तत्र सर्वे परस्परं वार्तालापं कुर्वन्ति स्म युद्धकाले संस्कृतेनैव। अतः युद्धमपि संस्कृतेन कर्तुं शक्यते। वयं युद्धार्थं संस्कृतं न वदामः, किन्तु संस्कृतभाषायाः प्रयोगार्थं प्रयत्नम् अवश्यं कुर्मः, जागरूकाः भवामः। अस्तु, समीचीनम्। अग्रे चलामः, आगामि अभ्यासं पश्यामः। शब्दाः सन्ति, तेषां द्विवचनं, द्वितीया विभक्त्याः द्विवचनं सम्यक् रूपेण पुनः पश्यामः एकवारं। पृष्ठसङ्ख्या 81 100, 81 अधिकं 100। संख्यां सर्वे प्रायः विस्मृतवन्तः वा अथवा स्मरन्ति? एकवारं पुनः अभ्यासं कुर्वन्तु, संख्यायाः पुनः स्मरणम् आवश्यकम्। अभ्यासः 1 अधिकं 100। पाठ्यबिन्दुः द्वितीया द्विवचनस्य मिश्रिताः प्रयोगाः। मिश्रिताः प्रयोगाः इत्युक्ते किम्? पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे। मिश्रितम् इत्युक्ते पुल्लिङ्गस्य प्रयोगः, स्त्रीलिङ्गस्य प्रयोगः, नपुंसकलिङ्गस्य च प्रयोगः। मिश्रिताः प्रयोगाः। समीचीनम्। अत्र प्रयोगाः सन्ति मिश्रिताः। बालौ आरोहतः, बालौ आरोहतः, द्वौ बालौ, एकं वृक्षम् आरोहतः, बालौ वृक्षम् आरोहतः, बालौ वृक्षम् आरोहतः, बालौ वृक्षम् आरोहतः, बालौ वृक्षम् आरोहतः। वृक्षः वृक्षः वृक्षौ, वृक्षं वृक्षम् अपि वृक्षौ। आरोहतः प्रयोगः भवति तर्हि वृक्षः इति प्रयोगः नास्ति, वृक्षं द्वितीया विभक्तिः भवति। चढ़ता है इति प्रयोगः भवति तर्हि द्वितीया विभक्तिः भवति। का विभक्तिः भवति? द्वितीया विभक्ति। बालः वृक्षः आरोहति अथवा बालः वृक्षम् आरोहति, किं शुद्धम्? बालकः वृक्षम् आरोहति। बालः वृक्षम् आरोहति। हाँ, काष्ठ इत्युक्ते किं? काष्ठ इत्युक्ते काठ, काठी, लकड़ी। लकड़ी लकड़ी को काष्ठं वदन्ति। अस्तु, समीचीनम्। बालः वृक्षम् आरोहति, बालः वृक्षम् आरोहति, वृक्षद्वयं, बालः वृक्षौ आरोहति। वृक्षौ इति प्रथमा विभक्ति मध्ये अपि वृक्षौ भवति द्विवचने, द्वितीया विभक्ति मध्ये अपि वृक्षौ। अत्र क्लेशः नास्ति। बहु अधिकाः सन्ति। बालः वृक्षम् आरोहति, बालः वृक्षम् आरोहति, बालः वृक्षम् आरोहति, बालः वृक्षान् आरोहति, बालः एकवचनं, वृक्षान् आरोहति। एवमेव बालः बालौ, बालौ वृक्षम् आरोहति, न क्षम्यताम्, आरोहतः, बालौ वृक्षम् आरोहतः, बालौ वृक्षौ आरोहतः, बालौ वृक्षान् आरोहतः। अत्र वयं केवलं द्विवचनं पठामः। द्विवचनस्य पुनः अभ्यासः। अंकनी अंकनी, अंकन्यौ, अंकनी अंकनी, अंकन्यौ। त्वम् आनयसि, त्वम् अंकनी अंकनी, आनयसि इत्युक्ते द्वितीया विभक्ति। त्वम् अंकनीम्
आनयसि, त्वम् अंकनीम् आनयसि, त्वम् अंकन्यौ आनयसि, स्त्रीलिंगे। अत्र कोष्ठके अस्ति प्रथमा विभक्तिः अस्ति, वयं द्वितीया विभक्ति मध्ये परिवर्तयामः, तत्रापि द्विवचनं। और पुल्लिंगम अस्ति तर्हि पुल्लिंगस्य द्विवचनं, स्त्रीलिंगम अस्ति आकारान्तम् अथवा ईकारं तर्हि आकारान्त अथवा ईकारान्त स्त्रीलिंगे द्विवचने, नपुंसकलिंग अस्ति तर्हि नपुंसकलिंगस्य द्विवचने। सः खादति, सः एकं फलं खादति, सः इतोपि और भी इतोपि एकं फलं खादति, सः फलं फलं च खादति, सः फले खादति। अभी थोड़ी देर पहले ही हमने अभ्यास किया था एक वचनम, द्विवचनम और बहुवचन। सः वस्त्रं क्रीणाति, सः वस्त्रे क्रीणाति, सः वस्त्राणि क्रीणाति, वस्त्रे इति द्विवचनं। तादृशाः एव प्रयोगाः अत्र सन्ति। आचार्य मैं बता आचार्य महोदय चतुर्थं वाक्यं वदतु। वयं ग्रामौ गच्छामः गच्छामः। सुंदर। नेहा छाया पंचमं वाक्यं। सुंदरं, सम्यक् अस्ति आचार्य महोदय। यूयम् आरक्षकौ पृच्छत। सुंदरं। प्रीति महोदय अस्ति वा? अहं वदामि। वदतु। षष्ठं वाक्यं। प्रीति महोदय युवा लेखन्यौ आनयतः। सुंदरम्। पुस्तके पठावः आवां। सुंदरं, बहु उत्तमम्। आवां पुस्तके पठावः। भारती महोदय। अनघा बले महोदय। अहं वदामि आचार्य। वदतु। भिक्षुकः सप्तमं वाक्यम्। आवां पुस्तके पठावः। सुंदरम्। अष्टमं वाक्यं कः वदति? आम् आम् आचार्य। भिक्षुकः भिक्षुके पृच्छति। पुनः एकवारं सावकाशं। भिक्षुकः भिक्षुकौ पृच्छति। सुंदरं। कोष्ठके शब्दः कः अस्ति? बॉक्स मध्ये, मंजूषा मध्ये। भिक्षुक माने भिखारी। नहीं, भिक्षुक ठीक है, लेकिन ब्लैंक में जो रिक्त स्थान बालिका। अयो रामा। बालिके। पुनः भिक्षुकः बालिके पृच्छति। जागृति महोदय नवमं वाक्यं। ते शकटौ क्रीणन्ति। पश्यन्तु, क्रीणन्ति अहं पाठितवान् न, अत्र आगतं। ते शकटौ क्रीणन्ति। सः ददाति, अहं ददामि, अहं ददामि। नाणकं, नाणकम् इत्युक्ते किं जानन्ति खलु? कॉइन। नपुंसकलिङ्ग शब्दानां पाठे आगतं। डॉक्टर अम्बरीश महोदय, भवान् वदति वा महोदय वाक्यं? अहं नाणके ददामि। सुंदरं। विनोद महोदय अग्रिमं वाक्यं भवती वदति वा? एकादशं शिष्यान् प्रश्नानि पृच्छन्ति। आपके सामने स्क्रीन होगी, आपके सामने स्क्रीन होगी विनोद महोदय। स्क्रीन में शब्द दिया है, वाक्य दिया है, 11वां वाक्य, 11। मेरी स्क्रीन आपको शेयर हो रही है, देखिए। विनोद महोदय। आम वदामि आचार्य। नेपाल महोदय वदतु। स्वागतम्। भवती आसन्दौ आनयति। सुंदरं। भवती आसन्दौ आनयति। अग्रिमं वाक्यं कः वदति? अनन्तरं मृणाल महोदय, अनन्तरम् अनघा सिकेर्कर् महोदय। 12 वाक्यं मीना महोदय। मीना राव। आम् आचार्य। छात्रः पीठे स्थापयति। सुंदरं।
पीठम पीठम पीठे स्थापयति। पीठम इत्युक्ते किम्? हिंदी भाषायां पीठ इत्युक्ते भिन्नः अर्थः अस्ति, मराठी भाषायां पीठ इत्युक्ते भिन्नः अस्ति, संस्कृत भाषायां पीठ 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 छोटा सा स्टूल व्यासपीठ बैठने के लिए यूज होता है। हिंदी भाषा के पीठ थपथपाना, पीठ मतलब पृष्ठभाग, और मराठी का पीठ मतलब खाली पीठ, आटा है ना? आटा अत्र पीठम इत्युक्ते स्टूल, छोटा सा टेबल जिसपे बैठ सकते हैं। हाँ। रक्षाबंधन वगैरह पे पूजा के समय भी बिठाते हैं, कई बार पूजा वगैरह। चौकी बोलते हैं। चौकी मराठी पाठ। हाँ वही। अत्र तत्पीठम् अस्ति। सुन्दर। मृणाल भवती वदतु अग्रिमं वाक्यं। महिलाः पुष्पे धरन्ति। सुन्दर। सुमति महोदय चतुर्दशं वाक्यं। महाराजः नर्तक्यौ आह्वयति। सुन्दर। महाराजः नर्तक्यौ आह्वयति। हाँ, यस्य क्रमांकः न आगतः अस्ति, जिसका नंबर नहीं आया, तादृशः कः अस्ति? अहं वदामि। अनका स्वीकार कर्म भवन आवाज नहीं आ रही। अहं वदामि वा महोदय? अनका महोदय वदामि। अहं वदामि। रक्षन्ता महोदय। अनका महोदय अत्र ध्वनिं सम्यक् करोतु कृपया। भवन्तः ऊरुके क्रीडन्ति। आपकी तरफ से रक्षन्ता महोदया उक्तवती, भवन्तः ऊरुकम् ऊरुकम् ऊरुके क्रीडन्ति। ऊरुकम् इत्युक्ते किम्? पैजामा, पैंट। उरु क्या आएगा कि गुरु कमे आएगा? ऊरुके। पुस्तकम पुस्तकम अथवा पुस्तके? पुस्तके। पुस्तक। फलम फलमे अथवा फले? फले। में उरुकम उरुके। अग्रे अस्ति अभ्यासः 2+100 2+100। पुष्पमहोदया उत्तरं वदतु। अग्रे पठतु। अभ्यास पृष्ठसंख्या पाठ्यबिन्दुः सूचना एतत् सर्वं पठतु प्रथमम्। पुष्पबेन ठक्कर। पृष्ठसंख्या 82+100 82+100 अभ्यास 82+1 100 अभ्यासः 2+100 2+100 सुंदर। त्रिषु लिंगेषु पाठ्यबिन्दुः त्रिषु लिंगेषु द्वितीयायां संज्ञा शब्दानां मिश्रिताः प्रयोगाः। सुंदर। सूचना उदाहरणानुसारं रूपाणि लिखित्वा वाक्यानि पूरयन्तु। सुंदर। बहुत उदाहरणमस्ति कविता कविताम् इति उदाहरणमस्ति। अग्रे इतोपि वाक्यानि पूरयन्तु। सः किं किं पठति? पूर्णमुत्तरम्। सः कथा कथां। सः ग्रन्थः ग्रन्थं। सः पत्रं पत्रं। सः श्लोकः
श्लोकं च पठति। हा, केवलम् उत्तरम् उत्तरं वदतु। उपरि शब्दः अस्ति कोष्ठके, मा वदतु। सः कवितां, कथां, ग्रन्थं, पत्रं, श्लोकं च पठति। सुन्दरं, बहु। सर्वे अवगच्छन्ति? स्पष्टं सर्वेषाम्? आम् आचार्य। द्वितीयं वाक्यं कः पठति? यस्य क्रमाङ्कः न आगतः, जिसका क्रमाङ्क एकमपि। सोनल दीक्षित अहं महोदय। वदामि वा? हाँ, अनिता महोदय स्वागतम्। आवां श्लोकौ पुस्तके अध्यायौ निबन्धौ कविते सूचने च लिखावः। सुन्दरं, बहु उत्तमं। किन्तु सरलम् अस्ति एतत् उत्तरम्। आवां लिखावः, आवां स्थाने बहुवचनं करोतु। आवां बहुवचनं किं भवति? आवां श्लोकान् आवां शब्दस्य बहुवचनं। आवां शब्दस्य बहुवचनं। अहम् आवां मां मां आवां शब्द आवां ने त्वम्। आवां शब्दस्य एकवचनं किम् अस्ति? माम् अहम् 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 अहं प्रथमा विभक्ति अस्ति। आवामिति अत्र आवामिति प्रथमा विभक्ति अस्ति। आवाम आवाम शब्द का से एक वचन से सुनना कहना है। मुझे थोड़ा संस्कृत समझ में नहीं आया, क्या पूछ रहे थे? हाँ, आवाम शब्द का एक वचन क्या बनेगा यहाँ पर? आवाम कौन सी विभक्ति का है? अहम। अहम। और अहम प्रथम विभक्ति। हाँ, प्रथम विभक्ति। तो अहम आवाम बहुवचन क्या बनेगा? अहम का माम बनेगा। मैं द्वितीय विभक्ति नहीं पूछ रहा अनिता महोदय, द्वितीय विभक्ति न पृच्छामि। अहम शब्द का एक वचन, द्विवचन और बहुवचन। अहम शब्द का एक वचन, द्विवचन और बहुवचन। हाँ, उसमें क्या बोलना है सर? मुझे समझ में नहीं आ रहा है। अहम का एक वचन क्या होता? अहम का द्विवचन क्या है? अहम का दो द्विवचन आवाम है। हाँ, और अहम का बहुवचन क्या है? अहम का बहुवचन वयम है। वयम। हाँ, तो वयम का प्रयोग करके वाक्य बोलना। इसी वाक्य को वयम का प्रयोग करके बोलिए। वयम श्लोकौ, इसमें द्वितीय विभक्ति का कुछ नहीं चेंज करना है ना? नहीं, बिल्कुल चेंज नहीं करना। वयम श्लोकौ च लिखामः। हाँ, अंतिम पर्यन्तं पठतु। वयम श्लोकौ पुस्तके अध्यायौ निबन्धौ कविते सूचने च लिखामः। सुंदर। आवाम को यदि बदला है तो वयम, आवाम प्रथमा विभक्ति। वयम श्लोकौ पुस्तके अध्यायौ निबन्धौ कविते सूचने च लिखामः। अहम लिखामि, त्वं लिखसि। समीचीनम्। हाँ, तृतीयः प्रश्नः अस्ति, मिश्रितः प्रयोगः अस्ति। कः प्रयत्नं करोति? अहं करोमि। अहम्। यस्य क्रमाङ्कः न आगतः। सोनल महोदय, सोनल दीक्षित वदति वा? सोनल महोदय, हाँ, स्वागतम्। आम् आचार्य। वदतु। हाँ, सः नहीं पता। मंचम। अच्छा, चिंता। लता आचार्य, लता महोदय प्रयत्नं करोति वा? अहं वदामि महोदय। चित्रा महोदय। सः मंचम, भवनं, गजम, अश्वान्, वृक्षान्, प्रसादान्, पर्वतान् च आरोहति। सुंदरं, बहु उत्तमं। पर्वतान् पूर्वं कः शब्द अस्ति? पर्वतान्तः पूर्वं प्रासादान्। हाँ, प्रासादः। प्रसादः मन्दिरस्य प्रसादः भवति, सः प्रसादः महाप्रसादः। प्रासादः इत्युक्ते राजमहल। सुंदरं। धन्यवादः। चतुर्थं वाक्यं मारिया महोदया वदति।
वदामि वदतु। तौ मंचान गजान अश्वान वृक्षान प्रसादान पर्वतान च आरोहतः। सुंदरम। तौ पर्वतान, पर्वतान्तः पूर्वं कः शब्दः अस्ति? मारिया महोदय, पर्वतान इससे पूर्वं कः शब्दः अस्ति? प्रसादान। प्रसाद अस्ति कि प्रासाद? इधर प्रसादाः प्रसादन, प्रासाद, प्रसादान। देखिए एक बार, प्रा है, प्रा, प्रासादान। अच्छा प्रसाद, प्रासादान। अच्छा प्रसादान पर्वतान च आरोहतः। सुन्दर। अनघा शिकेर्कर महोदय, माइक सम्यक् भवति वा? वदति वाक्यमधुना। पंचम काशी प्रयाग मथुरा अयोध्या च पश्यसि। प्रदर्शनी वाक्य किं लिखति भवती? ऊपर अनुस्वार लगाना है ना? हाँ, बाकी नहीं बोले। उनका आवाज नहीं आ रहा। हाँ, मुझे आवाज सुनाई दे रहा, मुझे सुनाई दे रहा। आप लोग मत बोलिए, आप लोग बीच में मत बोलिए, मुझे सुनाई दे रहा। हाँ, अनघा महोदया, प्रदर्शनी जैसा ब्रैकेट में लिखा है कोष्ठक में, आप वैसा ही लिखेंगे अथवा चेंज करेंगे? चेंज करेंगे। प्रदर्शनी मैं आप लोगों से नहीं पूछ रहा हूँ, अनघा शिकेरकर, अनघा महोदया से पूछ रहा हूँ। उनको बोलने दीजिए, उनको क्या समझ में आया। सॉरी। अनघा महोदया। प्रदर्शनी, प्रदर्शनी, प्रदर्शनीम। त्वं प्रदर्शनी पश्यसि न, त्वं प्रदर्शनीं पश्यसि। त्वं जंतुशालां पश्यसि, जंतुशाला पश्यसि न, त्वं जंतुशालां ग्रामं पश्यसि। एकमेकं वाक्यं। त्वं प्रदर्शनीं जंतुशालां ग्रामं काशीं प्रयागं मथुरां अयोध्यां च पश्यसि। अनघा वजे महोदय, अग्रिमं वाक्यं। वयं गृहं मंदिराणि छात्रावासं भोजनालयान् ग्रामान् नगरीः च प्रविशाम। प्रविशा अन्तिमं किमस्ति? प्रविशामः। प्रविशामः। प्रविशामः, वयं प्रविशामः। सुन्दरं। सप्तमं वाक्यं कः वदति स्वेच्छया? धन्यवाद आचार्य। अहं वदामि। रश्मि महोदय, रश्मि महोदय। ते पाठान् कादम्बरीं पत्रिकाः लेखान् वाक्यानि कथाः च पठन्ति। सुन्दरं, बहु उत्तमम्। अत्र पर्यन्तं सर्वेषां स्पष्टम्? अत्र वाक्यानि सप्त एव सन्ति। ते पठन्ति, इसको भी आप परिवर्तन कर सकते हैं चाहे तो। त्वं पठसि, यूयं पठथ, आवां पठावः। बीच का आप ऐसा ही रखिए, किंतु प्रारंभे क्रियापदम् अस्ति, अपि च तस्य कर्तापद कर्तृपदम्। एतत् परिवर्तयितुं शक्नुमः। पाठः बहुवचनम् अस्ति तर्हि पाठम् एकवचनं, पाठौ द्विवचनं, पाठान् बहुवचनम्, एवमपि परिवर्तनं कर्तुं शक्नुवन्ति। एक्सरसाइज को जितना बढ़ाना है, जितना विस्तार करना है, आप कर सकते हैं, किंतु अत्र पर्यन्तं स्पष्टम् अस्ति तर्हि कर्तुं शक्नुमः। अग्रे अस्ति अन्तिमं तथा मुख्यं
सर्वनाम शब्दानां द्वितीया विभक्तिम् अहं गतवर्गे अभ्यासं कारितवान् एकवचनं द्विवचनं बहुवचनं। पुनः एकवारं सम्यक् स्मरणार्थम् अत्र अस्ति, अहं वाचयामि अनन्तरम् उपरि अभ्यासं कुर्मः। अहम् आवां वयं वदन्तु सर्वे अपि, माइक म्यूट कुर्वन्तु सर्वे, माइक सब म्यूट कर दीजिए आप। निहाल महोदय भवान माइक अनम्यूट करो कि वा? आम् आचार्य। हाँ, सर्वेषां पक्षतः भवान वदतु, बाकी सब निहाल महोदयेन सह वदन्तु। अहम आवां वयं प्रथमा। मुझे बोलना है आचार्य। हाँ बोलना है आपको, इसलिए माइक अनम्यूट करने का है, सबको बोलना है लेकिन आपको माइक अनम्यूट करके बोलना है। ओके। अहम अहम आवां वयं प्रथमा। अहम आवाम वयम प्रथमा। माम आवाम अस्मान् द्वितीया। माम आसमान। माम आवाम, स्क्रीन अस्ति सामने, देखिए। पृष्ठ संख्या आचार्य जी 83 अधिकं 100। अस्तु, मृणालः भवती वदतु, अन्य सर्वे म्यूट कुर्वन्तु। मृणालः वदतु। स्क्रीन दृश्यते वा? स्क्रीन आपके सामने मैंने रखी, दिख रही सबको? आम महोदय। हाँ, आप सब म्यूट करिए, केवलम मृणालः वदति, माइक अनम्यूट करके। आप सब मृणाल के साथ बोलिए, मैं बुलवाता हूँ, मृणाल बोलेगी और आप सब मृणाल के साथ बोलिए। अहम आवां वयं प्रथमा। आवां वयं प्रथमा। अहम आवां वयं प्रथमा। अहम आवां वयं प्रथमा। माम आवाम अस्मान् द्वितीया। माम आवाम अस्मान् द्वितीया। माम आवाम अस्मान् द्वितीया। माम आवाम अस्मान् द्वितीया। त्वं युवां यूयं प्रथमा। त्वं युवां यूयं प्रथमा। त्वं युवां यूयं प्रथमा। त्वं युवां यूयं प्रथमा। अत्र त्वम् अस्ति, प्रथमा त्वं, द्वितीया विभक्ति त्वां। त्वां युवां युष्मान् द्वितीया। त्वां युवां युष्मान् द्वितीया। त्वां युवां युष्मान् द्वितीया। त्वां युवां युष्मान् द्वितीया। सुंदर। सह तौ ते प्रथमा। सह तौ ते प्रथमा। तं तौ तान् द्वितीया। तं तौ तान् द्वितीया। सा ते ताः प्रथमा। सा ते ताः प्रथमा। तां ते ताः द्वितीया। तां ते ताः द्वितीया। सह तौ ते इति वदामि अहं, तर्हि पुल्लिङ्गम् इति जानन्ति खलु सर्वे? आचार्य। हाँ, तर्हि तस्य द्वितीया विभक्ति अस्ति तं तौ तान्। सा ते ताः इति वदामि, तर्हि स्त्रीलिङ्गम् इति स्पष्टं खलु? आम् आचार्य। तस्य द्वितीया विभक्ति तां ते ताः। तत् ते तानि प्रथमा। तत् ते तानि प्रथमा। तत् ते तानि द्वितीया। तत् ते तानि द्वितीया। हाँ, नपुंसकलिङ्गे भेदः न भवति, प्रथमा विभक्ति समाना एव द्वितीया विभक्ति अस्ति। समीचीनम्, उत्तमः प्रयत्नः, अभिनन्दनम्। जागृति महोदय भवती वदति अग्रे मृणालस्य स्थाने। अस्तु, माइक अनम्यूट करोतु। अन्ये सर्वे बैकग्राउंड मध्ये वदन्तु, अन्ये माइक म्यूट कृत्वा वदन्तु। एषः एतौ एते प्रथमा। एषः एतौ एते प्रथमा। एतम् एतौ एतान् द्वितीया। एतम् एतौ एतान् द्वितीया।
एषः एतौ एते प्रथमा एषः एतौ एते प्रथमा एतम् एतौ एतम् एतौ एतान् द्वितीया एतम् एतौ एतान् द्वितीया एतत् पुल्लिङ्गे अस्ति जानन्ति सर्वे खलु आम् आचार्य समीचीनम् एषा एते एताः प्रथमा एषा एते एताः प्रथमा एताम् एते एताः द्वितीया एताम् एते एताः द्वितीया एषा एते एताः प्रथमा एषा एते एताः प्रथमा एताम् एते एताः द्वितीया एताम् एते एताः द्वितीया एतत् एते एतानि प्रथमा एतत् एते एतानि प्रथमा एतत् एते एतानि द्वितीया एतत् एते एतानि द्वितीया अत्र परिवर्तनं नास्ति एकवारमेव वदामि समीचीनम् अग्रे साई महोदय भवती वदति वा अहं वाचयामि वक्तुं शक्नोति वा अस्तु रानी पाठक महोदय हाँ साई महोदय वदति वा आम् आम् महोदय कृपया भवान् भवन्तौ भवन्तः प्रथमा भवान् भवन्तौ भवन्तः प्रथमा भवन्तौ भवतः भवतः द्वितीया भवन्तं भवन्तौ भवतः द्वितीया पुनः एक भवान् भवन्तौ भवन्तः प्रथमा भवान् भवन्तौ भवन्तः प्रथमा भवन्तं भवन्तौ भवतः द्वितीया भवन्तं भवन्तौ भवतः द्वितीया भवती भवत्यौ भवत्यः प्रथमा भवती भवत्यौ भवत्यः प्रथमा भवतीं भवत्यौ भवतीः द्वितीया भवतीं भवत्यौ भवतीः द्वितीया भवती भवत्यौ भवत्यः प्रथमा भवती भवत्यौ भवत्यः द्वितीया प्रथमा प्रथमा भवतीं भवत्यौ भवतीः द्वितीया भवतीं भवत्यौ भवतीः द्वितीया सुन्दरं रानी महोदय भवती वदति वा अग्रे अन्ये सर्वे पृष्ठतः वदन्ति खलु मौनं तु न उपविशन्ति आम आचार्य इन शब्दों की प्रथमा भी मैं आपसे इसलिए बुलवा रहा हूँ तो एक बार आपके मुख में वो अभ्यास के रूप में आने चाहिए उच्चारण में आने चाहिए कह कौ के प्रथमा कह कौ के प्रथमा कम कौ कान द्वितीया कम कौ कान द्वितीया कह कौ के प्रथमा कह कौ के प्रथमा कम कौ कान द्वितीया कम कौ कान द्वितीया का के काह प्रथमा का के काह प्रथमा काम के काह द्वितीया काम के काह द्वितीया का के काह प्रथमा का के काह प्रथमा काम के काह द्वितीया काम के काह द्वितीया किम के कानि प्रथमा किम के कानि प्रथमा किम के कानि द्वितीया किम के कानि द्वितीया सुंदरं बहु उत्तमम् अभिनन्दनं सर्वेभ्यः एतत् अधुना वयं कृतवन्तः एषः अभ्यासः उच्चारणस्य अभ्यासः रटनस्य आवश्यकता नास्ति
किन्तु उच्चारणस्य आवश्यकता अस्ति, अभ्यासस्य आवश्यकता अस्ति। अब यदि आप इनको रटते रहेंगे एतत् एते एतानि, तर्हि बहुकालं स्मरणं न भवति। किन्तु वाक्यरूपेण यदि प्रयोगं कुर्वन्ति, एषः बालकः अस्ति, अहम् एतं बालकम् आह्वयामि, सः युवकः अस्ति, अहं तं युवकम् आह्वयामि, सा बालिका अस्ति, अहं तां बालिकां पृच्छामि, एषा बालिका अस्ति, अहम् एतां बालिकां वदामि, एतत् पुस्तकम् अस्ति, अहम् एतत् पुस्तकं पठामि, तत् पुस्तकम् अस्ति, अहं तत् पुस्तकं स्वीकरोमि। एवं रूपेण एतत् तत् किं भवान् भवन्तः प्रयोगं यदि कुर्वन्ति, तर्हि वाक्ये एतेषां प्रयोगकारणेन रटनस्य अधिक आवश्यकता न भवति, किन्तु एतेषां ज्ञानं सम्यक् भवति। भवन्तः करिष्यन्ति खलु प्रयोगम्? आचार्य। तर्हि आगामी वर्गपर्यन्तं मध्ये दिनद्वयम् अवकाशः, तर्हि वयम् एतेषां वाक्यानां प्रयोगं कुर्मः। अद्य वयं सम्पूर्णं प्रयोगं द्वितीया विभक्ति मध्ये कुर्मः। प्रथमा विभक्ति द्वितीया, प्रथमा द्वितीया, प्रथमा द्वितीया, एवं प्रकारेण वयम् अभ्यासं कुर्मः, तर्हि एतत् सर्वं पठितं सार्थकं भवति। अग्रे अभ्यासः अस्ति, अहं 5 निमेषान् इतोपि स्वीकरोमि वर्गः। अनुमतिः अस्ति वा? अस्तु, तर्हि पाठः एषः पूर्णः भवति। सर्वनामानि, एतं वाक्यं पठतु रानी रक्षन्दा महोदय, सोनल दीक्षित महोदय। आम् आचार्य। प्रथमं वाक्यं पठतु कृपया। स्क्रीन् सम्मुखे अस्ति। अधुना वयं परिवर्तनं पठितवन्तः, तस्य प्रयोगः कथं भवति अत्र वाक्यम् उदाहरणरूपेण अस्ति। प्रथमं वाक्यं पठतु सोनल महोदय। पृष्ठसंख्या 83 अधिकं 100। सर्वनामानि, पाठ्यबिन्दुः सर्वनाम शब्दानां द्वितीया प्रयोगाः। सूचना ध्यानेन पठन्तु। सूचना अस्ति, ध्यानेन पठन्तु। प्रथमं वाक्यं सोनल महोदय पठति वा? अभ्यास 183 पृष्ठ पे पहला वाक्य। स्क्रीन आपकी दिख रही होगी आपके मोबाइल में, देख पा रहे हैं? हाँ आचार्य। प्रथमं वाक्यं पठतु। बालकः मां पृच्छति। उत्तमं। बालकः आवां पृच्छति। बालकः अस्मान् पृच्छति। सुन्दरं, बहु उत्तमम्, अभिनन्दनं। बालकः मां पृच्छति, बालकः आवां पृच्छति, बालकः अस्मान् पृच्छति। तीनों वाक्यों का पहला वाक्य। बालकः मां पृच्छति इत्युक्ते किं? कौन बताएगा? सोनल महोदय वदति वा? मुझको। हाँ, बालक मुझे पूछता है। मुझको पूछता है। हाँ, मुझे। बालकः आवां पृच्छति इत्युक्ते किं? बालक हम दोनों को पूछता है। क्या बात, बालक हम दोनों को पूछता है। और बालकः अस्मान् पृच्छति, कः अर्थः? हम सभी बालकः हम सबको पूछता है। सुंदर। द्वितीयं वाक्यम् एकवचनं द्विवचनं बहुवचनं। सुमति महोदय। अहं वदामि। हाँ, पठतु, वदतु। पूर्वा। बालकः त्वां पृच्छति। बालकः युवां पृच्छति। बालकः युष्मान् पृच्छति। कः अर्थः त्वां युवां युष्मान् इत्युक्ते? त्वां मतलब आपको, तुम्हें। त्वां मतलब तुझे, तुमको। एक व्यक्ति को मतलब आपको
और युवाम मतलब 2 व्यक्ति को, और युष्मान बहुत से व्यक्ति को। हाँ, तुम्हें, तुम दोनों को, तुम सबको। हाँ, वदतु तृतीयं वाक्यं। मारिया महोदय। बालकः हाँ, पठतु मारिया महोदय। अन्यः कः पठति? अहं पठामि वा महोदय? आं, पठतु तृतीयं वाक्यं। बालकः तं पृच्छति, बालकः तौ पृच्छति, बालकः तान् पृच्छति। हाँ, स्त्रीलिंगे अस्ति तर्हि पठतु। भवती पठतु। अस्तु, कः पठति अग्रे? अहं वदामि आचार्य। हाँ, वैष्णवी महोदय। बालकः तां पृच्छति, बालकः ते पृच्छति, बालकः ताः पृच्छति। सुन्दर। अग्रिमं वाक्यं कः पठति? हाँ, मारिया महोदय। अहं वदामि वा? मारिया महोदय वदतु। बालकः एतं पृच्छति, बालकः एतौ पृच्छति, बालकः एते पृच्छति। एतान् पृच्छति। सर मिस्टेक हुआ है लगता है, फिर से बोलते। बालकः एतं पृच्छति, बालकः एतौ पृच्छति, बालकः एते पृच्छति। एते पृच्छति। एतान् पृच्छति। सुन्दर। हाँ, स्त्रीलिंगे वदतु अनन्या महोदय। बालकः एतां पृच्छति, बालकः एते छात्रे पृच्छति, बालकः एताः पृच्छति। सुन्दरं, बहु उत्तमं। भवान्, भवन्तौ, भवन्तः एतस्य द्वितीया विभक्ति पुष्प महोदय। अस्तु, कः पठति? अहं वदामि वा? हाँ, वदतु। किसको बोले? हेलो। हाँ हाँ, वदतु। भवन्तं का ना? हाँ, भवन्तं का। जल्दी, समयः अल्पः अस्ति। भवन्तं, हाँ। बालकः भवन्तं पृच्छति, बालकः भवन्तौ पृच्छति, बालकः भवतः पृच्छति। सुन्दर। बालकः भवतः पृच्छति। हाँ, अन्तिमं वाक्यं कः वदति? आं वदामि। जागृति महोदय, स्वागतम्। बालकः भवतीं पृच्छति, बालकः भवत्यौ पृच्छति, बालकः भवतीः पृच्छति। सुन्दर। एतानि उदाहरणवाक्यानि सन्ति। एतस्य आधारेण अन्तिमपृष्ठे वाक्यानि सन्ति, तानि पूरयन्तु। प्रथम 3 वाक्यानि अहं, त्वं, सा। कः वदति? अहं शब्दस्य द्वितीया विभक्तिः। आम्। नेहाल महोदय वदति वा? अहं। हाँ, वदतु, भवती वदतु। अहं, मां, त्वं, सा, तां, तां, भवान्, भवन्तं, सः, तं, भवत्यः, भवतीः, वयं, अस्मान्, क्या बात है, आवां, भवन्तौ, काः, भवत्यौ,
भवत्यौ भवत्यौ का काम ताम् एषा एताम एताम् एताः एताः सम्यक् एतेषाम् आधारेण अधः चतुरधिकम् एकशतम् अभ्यासः अस्ति पूर्णं कुर्वन्तु सः अहम् आह्वयति अहम् इति द्वितीया विभक्ति किं भवति माम तर्हि उत्तरमस्ति सः माम् आह्वयति सः अहम् आह्वयति इति भवति वा सः माम् आह्वयति द्वितीयं वाक्यं सा भवतीं पश्यति सा भवतीं पश्यति सुन्दर जननी जननी तां स्पृशति स्पृशति इत्युक्ते स्पर्शं करोति टच स्पृशति स्पर्शं करोति चतुर्थं वाक्यमस्ति ते पुल्लिङ्गे त्वं तान् मा विस्मर तुमको मा विस्मर सुंदर धर्मः भवन्तं रक्षति सा भवत्यः स्मरति सा भवती स्मरति सर्वे यूयं पृच्छन्ति सर्वे युष्मान् पृच्छन्ति सुन्दर सर्वे युष्मान् पृच्छन्ति अग्रिमं वाक्यमस्ति भवान् एतां जानाति जानति न जानाति जानाति भवान् जानाति जानाति हाँ एतां जानाति किम हाँ एतस्य वाक्यस्य कः अर्थः भवान् एतां जानाति किम आप उसको जानते हो क्या हाँ आप इस महिला को इस बालिका को एतां जानाति किम जानते हैं क्या एषा महिला का अस्ति भवान् एतां महिलां जानाति किम आम अहम एतां महिलां जानामि अथवा न अहम एतां महिलां न जानामि नवमं वाक्यं सः त्वां न जानाति त्वां न जानाति सुन्दरं के अस्मान् पृच्छन्ति के अस्मान् पृच्छन्ति के अस्मान् पृच्छन्ति सुन्दरं के अस्मान् पृच्छन्ति समीचीनम् एवं प्रकारेण अत्र द्वितीया विभक्तिः सम्पन्ना भवति वयं द्वितीया विभक्त्याः पाठं पठितवन्तः अत्र वाक्यविस्तरे वयं द्वितीया विभक्त्याः पाठः अस्ति तं पाठं वयं पठिष्यामः 11 पाठः विभक्ति द्वितीया विभक्तिः अस्ति विद्यालयः अतः आगामी वर्गे वयं द्वितीया विभक्त्याः पाठं पठिष्यामः पूर्वम् एतस्य पाठस्य गृहकार्यं सम्पूर्णं कुर्वन्तु पर्याप्तः समयः अस्ति अस्माकं समीपे आम् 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 आचार्य वयं पाठं सम्यक् रूपेण पठामः विद्यालयः पाठम् एकवारम् अहं ह्यः वर्गे वाचितवान् वाचनं कारितवान् तर्हि तस्यापि वाचनं कुर्वन्तु तत्र विभक्तिं पश्यन्तु तस्य पृष्ठतः अपि अभ्यासाः सन्ति समयः अस्ति तर्हि तान् अभ्यासान् अपि पूरयन्तु पाठम् अहमत्र पुनः पाठयिष्यामि अधुना अत्रैव वयं स्थगितं कुर्मः अपि च पृष्ठसङ्ख्या 458 वाक्यव्यवहारः पुस्तकं तत्र सुभाषितानि सन्ति द्वितीया विभक्त्याः सुभाषितानि वसुदेवसुतं रामं स्कन्दम् अच्युतं केशवं त्रीणि सुभाषितानि अपि पठन्तु तत्र द्वितीया विभक्तिविषये अहं गतवर्गे ह्यः चर्चां कृतवान् अस्मि अधुना शान्तिमन्त्रं वदामः वर्गं सम्पन्नं कुर्मः सम्यक् उपविशामः सर्वेषां माइक म्यूट मौनं कुर्वन्तु माइक प्रथमां पङ्क्तिम् अहं वदामि अग्रे वयं सर्वे मिलित्वा वदामः किन्तु माइक सर्वेषां म्यूट भवतु ॐ सर्वे भवन्तु सुखिनः
ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांतिः शांतिः शांतिः। सर्वेभ्यो नमः। शुभ संध्या। नमो नमः महोदय। नमो नमः। शुभ संध्या। धन्यवाद। नमो नमः। वो पुस्तक पे लिखे तो चलता है। नमो नमः। आचार्य पुस्तके लिखन्तु नो चेत् सञ्चिकायां लिखन्तु। उत्तराणि सञ्चिकायां उत्तरपुस्तिकायां टिप्पणी पुस्तिकायां लिखन्तु। और पुस्तक में लिखना है तो पेंसिल से लिखिए, पेन से नहीं लिखना। आम आचार्य धन्यवाद। नमो नमः आचार्य। स्वागतम। नमो नमः। पुनर्मिलामः। धन्यवाद आचार्य।